पुनः प्रभातं पुनरेव शर्वरी पुनः शशाङ्कः पुनरुद्यते रविः। कालस्य किं गच्छति याति यौवनं तथापि लोकः कथितं न बुध्यते। कालगतिमाश्रित्य कर्मपन्थानं समाश्रयन्तः संस्कृति संसाधकाः सहृदयाः वार्तावलीदर्शकाः नीतीशपक्षतः सादरं सानन्दं च स्वीकुर्वन्तु समभिवन्दनम्। सश्रद्धं सत्कर्तुं समायाता इयमहं लता अपि समाराधकान् संस्कृतप्रियान् सहृदयान् श्रोतृवृन्दान्। समयगतिं सन्धार्य समाचरतां मानवानां जीवनं तु सर्वदा एव समधिगच्छति सानन्दमग्नताम्। सर्वथा सत्यम्। अस्माकम् अद्यतनं सुभाषितमपि कालमहत्त्वबोधन संयुतम् एव अत्र प्रस्तूयमानमस्ति। अकाले कृत्यमारब्धम् कर्तुर्नाथाय कल्पते तदेव कालारब्धम् महतेर्थाय कल्पते। उचित समय पर आरंभ नहीं किया गया कार्य उस कार्य को करने वाले के लिए लाभदायक नहीं होता, पर उसी कार्य को उपयुक्त समय पर आरंभ कर दिया जाए तो वह कार्य बड़े हित साध जाता है। Task that is not begun in time does not bring desired results, but the same task, when executed timely, results in great benefits for everyone. नीतीश, सर्वथा सम्यक् उपदिष्टम् अत्र सुभाषितेन। नाम यथा कालं कृतानि काम्यानि कृत्यानि एव कर्मफलदायकानि भवन्ति इति। दर्शकाः, इदानीं कार्यक्रमस्य अग्रिमां प्रस्तुतिं प्रति वर्धामहे, यत्र समयेन संसरति संसारे नानाघटनाः समाचारस्वरूपे संस्कृतेन प्रस्तोष्यन्ते। पंजाबे प्रधानमन्त्रिणः सुरक्षा व्यवस्थायां जाता अतीव अनवधानता। हुसैनीवाला स्थानगमन समये एकस्मिन् सेतौ प्रदर्शनकारिभिः मार्गः अवरुद्धः, यत्र प्रधानमन्त्री 15 तः 20 निमेषात्मकं कालं यावत् बद्धप्रायः इव जातः। प्रधानमन्त्रिणः सुरक्षायाम् अनवधानताम् आलक्ष्य राष्ट्रपतिः उपराष्ट्रपतिः च चिन्तां प्रकटितवन्तौ। प्रधानमन्त्रिणः मोदिनः पंजाब यात्रावधौ सुरक्षायाम् अनवधानताम् आलक्ष्य अन्वीक्षणाय केन्द्रीय गृहमन्त्रालय पक्षतः घटिता त्रिसदस्यीयान्वीक्षण समितिः फिरोजपुरे घटनास्थलस्य समीक्षणं कृतवती। समितिः यथाशीघ्रम् अन्वीक्षणपरं प्रतिवेदनं प्रदातुमस्ति आदिष्टा। अशेषे हि देशे कोरोना संक्रमणं तीव्रगत्या प्रवर्धते। रामकेन्द्र प्रशासनेन राज्येभ्यः पत्रं विलिख्य कोरोनारोधी प्रबन्धनं सुस्थापयितुं जनपदस्तरेषु उपजनपदस्तरेषु च नियन्त्रणकक्ष निर्माणाय आदिष्टम्। अनेकेषु राज्येषु नियमाः काठोर्येन प्रवर्तन्ते। केन्द्रीय स्वास्थ्य मन्त्री डॉक्टर मनसुखः माण्डवीयः अखिल भारतीय आयुर्विज्ञान संस्थानस्य यात्रां कृत्वा संक्रमणग्रस्त चिकित्सकानाम् उपचारिकाणां च स्थितेः समीक्षणं कृतवान्। चीन पक्षतः पेंगोंग सरोवरे सेतु निर्माण सूचना विषये विदेश मन्त्रालयेनोक्तं यत् अस्मिन् घटनाक्रमे भारतं सूक्ष्मेक्षिकया सर्वं समीक्षमाणम्। विदेश मन्त्रालयेनोक्तं यत् अस्य सेतुः निर्माणं यस्मिन् क्षेत्रे प्रचलति तत्र प्रायः 60 वर्षतः चीनदेशेन अवैधरूपेण नियन्त्रणं कृतमस्ति, यद्धि भारताय सर्वथा अस्वीकार्यम्। पर्वतीय क्षेत्रेषु प्रबलः हिमपातः अपि च समतल क्षेत्रेषु वृष्टिकारणात् अनेकेषु राज्येषु शीतप्रकोपः वर्धितः। हिमाचलप्रदेशस्य मनाली क्षेत्रे तत्समीपवर्ति क्षेत्रेषु प्रबल हिमपात कारणेन धरा हिमाच्छादिता जाता, यत्र पर्यटकेभ्यः प्रभूतानन्दः अवाप्तः। सामाजिक कार्यकर्त्री पद्मश्री पुरस्कारेण च सम्मानिता सिन्धुताई सपकालः पुणे नगरे निधनम् उपगता। तया स्वीये परोपकारपूर्णे जीवने 1,000-अधिकाः अनाथ बालकाः आसन् परिपालिताः। स्वीय सामाजिक सेवार्थं तावत् सिन्धुताई सपकालः अनेक पुरस्कारैः अपि सभाजिता जाता।
जोहान्सबर्ग निकष स्पर्धायां दक्षिणाफ्रीकादलं भारतं 7 क्रीडक सुरक्षापूर्वकं पराजित्य स्पर्धात्रय समन्वित श्रृङ्खलायाम् एकं विरुध्य एकेन अङ्केन समत्वं भजते। तावत् तृतीया अन्तिमा च निकष स्पर्धा आगामि मंगलवासरे केपटाउन क्रीडा प्राङ्गणे क्रीडिष्यते। लते सर्वपुरातनी रमणीया सुतरां समृद्धा च अस्ति अस्मदीया भारतीया ज्ञानपरम्परा, या हि अनुदिनं नवतामेव उपैति। एतस्याः एव नवता संवलितायाः भारतीय ज्ञानपरम्परायाः साधकं सिद्ध्यति खड्गपुरस्य भारतीय प्रौद्योगिकी संस्थानम्। वार्तावली वीक्षकाः आयान्तु तावत् नववर्षमुपलक्ष्य IIT खड्गपुर द्वारा सम्पादितस्य अद्भुत ज्ञान प्रदर्शनस्य सिंहावलोकनं कुर्मः एतेन वृत्तविशेष प्रस्तुतिक्रमेण। भारतस्य प्राचीना सभ्यता कियती अप्रतिमा सुसंस्कृता सुदृढ़ा च आसीत् अस्मिन् विषये जायते अनुदिनं चर्चा लिख्यन्ते च पुस्तकानि प्रतिवर्षम्। वर्षेभ्यः कतिपयैः पाश्चात्येतिहासकारैः वस्तुतः तिरोहितम् आसीत् भारतीय पुराज्ञान गौरव सभ्यता संस्कृति विषयकं तथ्यं विसंगतिपूर्ण लेखनेन भ्रमोत्पादक वक्तव्य पुरस्करणेन च। परञ्च साम्प्रतं IIT खड़गपुर सदृशया संस्थया वैज्ञानिक प्रमाण तर्क तथ्यानुगतं विशिष्टं कार्यम् ऐषमः कालन्धर लोकार्पण द्वारा अस्ति कृतम्। अनेन हि कथं वैदिकी संस्कृतिः आसीत् पुराचीना समृद्धा, कथञ्च पुरातत्त्वाध्ययनास्तित्वयुता सिन्धु सह सभ्यता अपि आसीत् सुस्थिता, किञ्च कैः प्रमाणैः आसन् आर्यजनाः मूलभारतवास्तव्याः इति सर्वं प्रमाणपुरस्सरम् अस्ति साधितम्। सद्य एव IIT खड़गपुरस्य सेंटर ऑफ एक्सीलेंस फॉर इंडियन नॉलेज सिस्टम केन्द्रस्य अध्यक्षेण प्रोफेसर जॉयसेन वर्येण अस्य अतिविशिष्ट कालान्धरस्य विहितम् अस्ति विशिष्ट संकल्पनानुसंधान परकं सुविशिष्ट कार्यम्। There has been a problem with Indian history, the way the Indian history has been interpreted by the colonial hangover, the Western mindset, and other influences from different political agendas which has existed in this country for the last 150 years. But the time has come to revive the ancient wisdom, the recognition of the sacred of the Vedas, and to reinterpret the archaeological and the semantic iconographic relics of Bharatvarsha, the reinterpretation of the Indus Valley civilization, and the rebuttal to one of the most damaging myths which has destroyed the continuity and the truth of our Indian history, which is the rebuttal to the Aryan invasion myth. Recovery of the foundations of Indian knowledge systems, अर्थात भारतीय ज्ञान परंपरा संस्थापनायाः पुनरुज्जीवनम् इति शीर्षकयुतः ऐषमः एषः कालान्धरः वस्तुतः प्रस्तौति 12 साक्ष्याणि 12 मासक्रमे, ये हि सन्ति सर्वाणि वैदिकशास्त्रसम्मतानि सिन्धुघट्ट सभ्यतायाः उपलब्ध पुरातात्विकावशेष स्वरूपाणि च। श्रीयुक्त जयसेन महोदयैः परिकल्पिता एषा वर्षपञ्जिका अवश्यं भारतीय जनमानसेषु भारतीय ज्ञानपरम्पराम् अधिकृत्य प्रचलितमिथ्यावधारणा विनाशने सहायिका भविष्यतीति न कोऽपि संशयः। भारतीय समाजस्य या देदीप्यमयी ज्ञान परंपरा सहस्राब्दैः सनातन स्वरूपे संरक्षिता, तस्याः एव मूर्त निदर्शनं वस्तुतः अस्ति अस्मिन् कालन्धरे प्रस्तुतम्।
वार्तावल्यै सुनीलः जोशी। दर्शकाः यथा विदन्तः एव सन्ति भवन्तः यत् सकलविद्या संभृतं नवता समन्वितं च राजते संस्कृतं वाङ्मयम्। न हि केवलमेतत् प्रत्युत एतस्य वाङ्मयस्य साधकाः अपि सन्ति तथा भूताः विद्वांसः ये नैजेन सर्जनशीलमानसेन लेखनशक्त्या च संस्कृतसाहित्ये गर्भितान् विचारान् उद्भावयन्ति। नीतीश एतेषु एव विद्वज्जनेषु एका अन्यतमा विदुषी प्रथितलेखिका च अस्ति अद्य अग्रिमे त्रिज्यान्तर्गत साक्षात्कार प्रभागे विराजमाना। आम्, सा हि विदुषी साहित्य अकादमी पुरस्कारेण अपि प्रत्यग्रतः एव बहुमानिता। दर्शकाः, इदानीं विशेष संवादद्वारा जानीमः संस्कृतपरकान् तस्याः एव विदुष्याः नाम डॉक्टर मंजुषा कुलकर्णी वर्यायाः विचारान्। सद्यः एव साहित्य अकादमी द्वारा पुरस्कारं प्राप्तवत्यै डॉक्टर मंजुषा कुलकर्णी वर्यायै सस्वागतं सवर्धापनं नमोस्तु। जी महोदय, मम प्रथमः प्रश्नः अस्ति यत् साहित्य अकादमी द्वारा प्रदीयमानं प्रतिष्ठितं पुरस्कारविशेषं भवती विजितवती, तर्हि ज्ञातुकामः यत् किं पुस्तकम् अनूद्य भवती तावत् विजितवती इमं पुरस्कारम्? मराठी भाषायाः प्रकाश वाटा इति डॉक्टर प्रकाश बाबा आमटे महोदयस्य यः विख्यातः समाजसेवकः तस्य आत्मकथा वर्तते, तस्याः कथायाः अनुवादः प्रकाशमार्गाः इति नाम्ना संस्कृते यत् मया अनुचरितं तस्य कृते साहित्य अकादम्याः पुरस्कारः सम्प्राप्तः इति आनन्दस्य विषयः। सत्यं। वस्तुतः अहं पश्यन् आसम्, इदानीमपि पश्यन् अस्मि यत् भवदीयः समग्रः रचनासंसारः यः अस्ति स वस्तुतः भाषात्रयसम्बद्धः। तत्र परं ज्ञातुकामः विशेषतः अहं यत् कस्यां भाषायां सहजतया इष्टं भवति भवत्या यत् किमपि लेखनीयम्, अथ एतस्मिन्नेव सम्बद्धे मम प्रश्नः यत् संस्कृतसंवर्धनाय किं किं विशिष्टलेखनप्रकारं भवती सृजति? आम्, संस्कृतभाषा नाम भारतदेशस्य स्वयं प्रकाशः विद्यते। कला, संस्कृति, ज्ञान, विज्ञानस्य दर्पणः। जगति विद्यमानानां भाषाणां स्रोतः दीपस्तम्भोऽपि संस्कृतभाषा एव। यां भाषां विश्वं समादरेण पश्यति, पठति, जानाति, संस्करोति, संशोधनं प्रचलति यस्यां भाषायां तस्यां कार्यमेतद् गच्छेत् इति मम अन्तःप्रेरणा तु अस्ति एव। मराठी भाषा तु मम मातृभाषा अस्ति, संस्कृतभाषा मम आत्मभाषा। नाम यथा अस्माकं देहः वर्तते तथा च तन्मध्ये आत्मा यदि न विद्यते चेत् देहस्य न तत्र कोऽपि महत्वं। तथैव मराठी भाषा तु मम प्रिया अस्ति एव, परन्तु तथापि संस्कृतभाषा मम आत्मगता भाषा, मम प्रियतरा, मम प्रियतमा भाषा अस्ति। अतः मराठी मध्ये, हिंदी मध्ये, संस्कृत मध्ये तिसृषु भाषासु सदैव लेखनं प्रचलति एव। परन्तु अत्याधिक आनन्दः भवति यदा अहं संस्कृते किमपि लेखनं करिष्ये। तस्यैव आम् भवान् पृष्टवान् खलु संस्कृतप्रसाराय, संवर्धनाय, प्रसाराय किं किं कृतमिति। यथा अहम् अनुवादरूपेण कार्यरता अस्मि तथैव संस्कृतप्रसारार्थं विश्वविद्यालयेषु अपि छात्राणां संख्यासंवर्धनार्थं नैकाः प्रयत्नाः समाचरिताः मया। आम्, 2002 मध्ये अस्माकं सर्वकारीयमहाविद्यालये प्रयोगः एकः समाचरितः, यः प्रयोगः अधुना डीडी अस्माकं वार्तावली मध्ये अपि हिन्दीगीतानां संस्कृतानुवादः इति प्रकल्पोऽयं यत् प्रचाल्यते, तादृशः उपायः मया तदा समाचरितः आसीत्। शताधिक हिन्दीगीतानां संस्कृतानुवादः कृतः आसीत्। अनन्तरं मराठी मध्ये यत् उखाणा इति साहित्यप्रकारः वर्तते, लोकसाहित्यप्रकारः,
तस्य संस्कृते आनयनम् इत्यपि नाम तस्य पुस्तकमपि मया निर्मितमस्ति यत् एकः एव उखाणा प्रकारः मराठीमध्ये अनुक्षणं संस्कृतमध्ये पुस्तके लभ्यते। तेन संस्कृतभाषा प्रसारः महिलावर्गेषु पुरुषवर्गेषु उत्सवनिमित्तेषु सहजतया भवितुमर्हति। व्याख्यान प्रवचन भाषणादिकेषु अपि यत्र कुत्रचित् शक्यते तथा प्रयत्नाः साफल्यते। जी महोदय, भवती महाराष्ट्रलोकसेवायोगस्य परीक्षामपि नाम उत्तीर्णवती। वस्तुतः तत्र संस्कृतविषयमादाय वस्तुतः नाम प्रचारप्रसारवर्धनाय ईदृशव्यक्तिमत्वं वस्तुतः विशेषतः प्रशंसास्पदं भवति। तर्हि तदुपलब्धिविषये कृपया संस्कृतप्रियान् अन्यान् जनान् विज्ञापयतु। आम्, वयं केवलं संस्कृतं सरलं विद्यते, सहजतया वक्तुं शक्नुमः इति केवलं वदामः, भाषणे वदामः चेत् तथा न ज्ञायन्ते जनाः। यदि वयम् उदाहरणरूपेण स्वस्यैव उदाहरणम् उपस्थापयामः चेत् सम्यक् भवेत् इति मनसि आसीत्। अतः एतादृशस्पर्धापरीक्षासु संस्कृतविषयं स्वीकृत्य संस्कृताध्ययनम् अधिगत्य सम्यक्तया वयं प्रशासकीय अधिकारिरूपेण कार्यरताः भवितुं शक्नुमः। अतः महाराष्ट्रलोकसेवा आयोगे तथा च वयं जानीमः UPSC मध्ये केन्द्रीयलोकसेवा आयोगेपि संस्कृतविषयम् अधिकृत्य छात्राणाम् अधुना संवर्धनं जायमानं वर्तते। ते अधुना उत्तीर्णाः भवन्ति, अधिकारिरूपेण कार्यरताः जायमानाः सन्ति। तर्हि महाराष्ट्रलोकसेवा आयोगतः अहं संस्कृतभाषाम् एव तत्र चित्वा अधिकारिरूपेण प्रथमगुणाङ्कनेन तत्र समागता। अधुना अधुना अत्र गेजेटेड् क्लास् 1 ऑफिसर् राजपत्रित अधिकारिवर्ग 1 रूपेण कार्यरता अस्मि। एवं मया एतस्मिन्नेव सन्दर्भे दृश्यते यत् भवती महाराष्ट्रप्रशासने प्रथमपूर्णकालिक महिला भाषा सञ्चालिकारूपेण कार्यरता आसीत् पूर्वं। तस्मिन् सन्दर्भे संस्कृतस्य कथं कार्यम् उपयोगः नाम भवादृशैः संस्कृतप्रियैः अथवा भवादृशाभिः संस्कृतप्रियाभिः विहितः उपयोगः? आमां सत्यं वदामि यत् प्रशासकीय अधिकारिरूपेण कार्यरता यदि वयं भवामः चेत् वयम् अतीव अधिकारेण स्नेहेन च संस्कृतस्य प्रसारं कर्तुं शक्नुमः, समर्थाः भवेयुः वयं। यदा भाषासञ्चालिकारूपेण तत्र अहं पदं स्वीकृतवती तदा केवलं संस्कृतस्य कारणेन एव तत् कर्तुं शक्ताहम् इति स्वाभिमानेन वक्तुम् इच्छामि। तत्र परिभाषाकोशनिर्माणकार्यं बृहत् प्रकल्पकार्यं चलति महाराष्ट्रप्रशासनद्वारा। तत्र विश्वविद्यालयेषु नैकानां विषयाणाम् अध्यापनं मराठीभाषायां भवेत् इति सर्वकारीया भूमिका वर्तते। तत्र संस्कृतस्य अतीव लाभः परिभाषा निर्माणार्थं। जगति विद्यमानानां भाषाणां यदि वयम् अभ्यासं कुर्मः चेत् केवलं संस्कृतभाषा एव एका एव भाषा विद्यते, यतः वयं नैकानां शब्दानां समुत्पन्नतां कर्तुं शक्नुमः। जी अवश्यं, नैकेषां शब्दानाम् इति वस्तुतः। भवती बालाधिकारविषये, महिलाधिकारविषये अथ यथा उक्तं भवत्या यत् संस्कृताधिकारविषये अपि कार्यं कृतमस्ति प्रशासनपक्षतः, तर्हि नाम संस्कृतविज्ञा प्रशासनाधिकारसम्पृक्ता भवति। बालानां सन्दर्भे संस्कृतस्य प्रवर्धनं भवेत्, तदर्थं किं विशेषतः नाम सन्देशं प्रदातुं शक्नोति इति? आम्, पश्यतु, बालकाः वा युवाः, यूनः, बालकाः वा यूनः अस्माकं सम्पत्तिः भारतस्य। वयं एतेषां कृते संस्कृतस्य महत्त्वं केवलं वक्तव्येन न ज्ञापयितुं शक्नुमः। यतोहि उदरभरणस्य प्रश्नः यदा संस्कृतभाषातः उद्घाटितः भवेत्, परिपूरितः भवेत्, तदा संस्कृतभाषाध्ययनं प्रति जनाः स्वयमेव आगच्छेयुः। तदर्थम् अधिकारिरूपेण वयं कस्मिन् क्षेत्रे केषु क्षेत्रेषु संस्कृतस्य उपयोगः भवितुमर्हति इति प्रसारः एव अधिकारिरूपेण मया कृतः।
पाठशालामध्ये वा अग्रे गत्वा महाविद्यालयस्तरे बालकाः यदि संस्कृतं पठेयुः चेत् अग्रे ते किं किं कर्तुं शक्नुमः, केवलं शिक्षकरूपेण कार्यरताः न भवेयुः, ते इतोपि अन्येषु क्षेत्रेषु स्वस्य सम्यक् कार्यरूपेण ते तत्र एकां प्रशस्तिं प्राप्नुवन्ति, प्राप्तुं शक्नुवन्ति इति प्रसारस्य विषयः मया तत्र कृतः आसीत्, समाचरितः आसीत्। संस्कृतब्रीदवाक्यानामपि तत्र निर्माणं नैकेषु स्थानेषु, नाम यत्र मराठी मध्ये आसीत् तत्र अहं संस्कृते कृतवती। तथा च युवकानां कृते एतादृशस्पर्धापरीक्षासु यथा MPSC UPSC द्वारा प्रशासनिकक्षेत्रे तेषाम् आगमनं सम्भवेत्, तत्रापि प्रसारः समाचरितः। तादृशं यशः अपि यशः अपि प्राप्तम्। जी, बहु सम्यक्। तर्हि महोदय, भवत्या सह संवादः अयं वस्तुतः बहु प्रेरणाप्रदः सिद्धः। तदर्थं वस्तुतः भवत्या समयः निष्कासितः अस्मदर्थं वार्तावल्यार्थं, तदर्थं पुनरपि अहं स्वधन्यवादं नौमि। धन्यवादाः। शोभनं नीतीश, वार्तावल्यै निर्धारितः अर्धहोरात्मकः कालः द्रुतगत्या गच्छति इति मे प्रतिभाति, अतः इदानीम् अग्रिमप्रस्तुतिविषये शीघ्रं प्रबोधयतु अस्मदीयान् दर्शकगणान्। एवं प्रियाः दर्शकाः, स्पर्धागीतपरिणामसङ्घोषणस्य समयः एषः समागतः। तर्हि सूचयामः सर्वान् यत् गीतानुवादस्पर्धायाः परिणामप्रख्यापनदिवसे पुनरपि विजेता अस्ति चितः डॉक्टर CR नागपालवर्यः। वार्तावलीपक्षतः भूरिशः वर्धापनानि भवते महोदय। एतत् अनूदितं गीतं कर्णप्रियध्वनिना लयतालपूर्वकं च प्रस्तौति मुम्बै वास्तव्यः अंकितसिन्हाः। मान्यवरं गायकं प्रति अपि वयं शुभकामनाः प्रकटयामः। पितुराशिषो गृहणानायाहि याहि त्वं सुख संसारं वृन्दे। पितुराशिषो गृहणानायाहि याहि त्वं सुख संसारं वृन्दे। मात्रालय स्मरणं न जायेत श्वशुरालय प्रेम यद्विन्देह। पितुराशिषो गृहणानायाहि याहि त्वं सुख संसारं वृन्दे। स्नेहेन मया पालितासि तथा कोरकाणि यथा कुसुमानि यथा। बाल्येऽसि मया सन्दोलिता त्वं मम बाहुभ्यां हिन्दोला यथा। मम कीनो पवन शाक्ये मृदुले प्रतिफलं हि सुरभिं तं विन्देह। मात्रालय स्मरणं न जायेत श्वशुरालय प्रेम यद्विन्दे। यज्ञेः बधन्ते अस्ति भाग्यं तद्गेः सदा राजं ते भवे। हास्यातपोधर्यो विकसेत् मुरुधुन्युल्लास किरीटो भवे। यज्योतिः कदापि न मन्दाये रूपं शृङ्गारं यद्विन्देह। मात्रालय स्मरणं न जायेत श्वशुरालय प्रेम यद्विन्दे। तावत् अग्रिमं स्पर्धागीतमस्ति अनुवादप्रेषणार्थम् एतत्।
सरफरोशी की तमन्ना अब हमारे दिल में है, सरफरोशी की तमन्ना अब हमारे दिल में है। देखना है जोर कितना बाजुए कातिल में है, सरफरोशी की तमन्ना अब हमारे दिल में है। एतस्य गीतस्य यथालयं यथासमयं च अनुवादं कृत्वा अत्र प्रदर्श्यमानं दिनाङ्कं यावत् प्रेषयितुं निवेदयामः वयम्। नीतीश, समयसूचिका साम्प्रतं कार्यक्रमस्य समापनार्थं संसूचयति। तावत् कालावधिं परिपालयन्तः वयम् इदानीमेव कार्यक्रमस्य समापनं संघोषयामः। वीक्षकाः, कार्यक्रमः एषः कथमिव भवतां मनांसि रञ्जयति, भवतां कृते कियान् ज्ञानवर्धकः च संतिष्ठते इति विज्ञापयितुं स्वीयप्रतिक्रियाः अवश्यं प्रेषयन्तु। तदर्थं ddnews4sanskrit@gmail.com इत्यत्र सन्देशप्रेषणं सर्वथा शक्यम्। तावदागामि सप्ताहे पुनरागमनाय साम्प्रतं च प्रस्थानाय अस्माकं निवेदनं स्वीकुर्वन्तु। परं कोरोनातः संरक्षणाय सुरक्षायाः उपायत्रयम् अवश्यम् अवधारयन्तु, स्वस्थतां च समाचरन्तु। यतः व्यायामान् लभते स्वास्थ्यं, दीर्घायुष्यं बलं सुखम्, आरोग्यं परमं भाग्यं, स्वास्थ्यं सर्वार्थ साधनम्। नमो नमः। गच्छेयुस्तज्जीवन क्षणिकानि विश्रान्ते शीतल छायासु, कण्टकोऽपि कदाचिन लग्नो भवेत्, पदयुगले ते मम लाडीते, तद्द्वारतो दुःखं दूरी भवेत्, यद्द्वारेण द्वारं युज्यते, मात्रालय स्मरणं न जाये, श्वशुरालय प्रेम यदिन्दे, पितुराशिषो गृह्णाना याहि, याहि त्वं सुख संसारम्